வக்ரதுண்ட மகாகாஜ சூரிய கோடி சமப்ரபா நிர்விக்னம் குரு மே தேவ சர்வ கார்யேஷு சர்வதா கணநாத சரஸ்வதி ரவி சுக்ர ப்ரஹஸ்பதி பஞ்சீதானி ஸ்மரேன்நித்யம் வேதவாணி ப்ரவர்த்ததே. குருர் பிரம்மா குருர் விஷ்ணுர் குருர் தேவோ மகேஸ்வரஹ குரு சாட்சாத் பரப்ரஹ்ம தஸ்மை ஸ்ரீ குரவே நமஹ. குரவே சர்வலோகானாம் பிஷஜே பவரோஹிணாம் விதலே சர்வ வித்யானாம் தட்சிணாமூர்த்தலே நமஹ. ஸ்ருதி ஸ்மிருதி நதி பூர்ணம் சாஸ்திர கல்லோல சங்குலம் விஷ்ணு பக்தி மஹாபேனம் வந்தேஹம் சௌனகார்ணவம். சர்ணோ தேவீரபிஷ்டயாபோ பவந்து பீதலே சன்யோரபிஸ்ரவந்து நஹ. அதஃ பிரதமம் காண்டம். ஓம் யே த்ரீ சப்தாஃ பரியந்தி விஸ்வா ரூபாணி விப்ரதஃ வாசஸ்பதிர்பலாதேஷாஹம் தன்வோ அத்யதாது மே. புனரேஹி வாசஸ்பதே தேவேன மனசா சஹ வசோஷ்பதே நிரமயமய்யேவாஸ்து மயி ஸ்ருதம் இஹைவாபிவித நோபே ஆத்ரீ வஜ்ஜயா வாசஸ்பதிர்நிகச்சது மய்யேவாஸ்து மயி ஸ்ருதம் உபாஹூ வாசஸ்பதிருபாஸ்மாம் வாசஸ்பதிர்வயதா ஸ்வம் ஸ்ருதேன கமே மஹிமா ஸ்ருதேன விதாதிஷி வித்மா ஷரஸ்ய பிதரம் பர்ஜன்யம் பூரீதாயசம் வித்மோஷ்வஸ்ய மாதரம் பிருத்திவீம் பூரீவர்பதம் ஜ்யாகே பரிணோ நமாஸ்மானம் தன்வம் கிருதி வேணுர்வரீயோராதீரபத்மேஷாம் சாகிருதி வ்ருக்ஷய்யத்தாவ பரிஷஸ்வஜான ஸ்புடம் ஷரமர்ச்சம் த்ரிபும் ஷரோமஸ்மத்யாமஜதிஜிமிந்திரா யதாத்யாஞ்ச பிருதிவீஞ்சாந்தஸ்திஷ்டதிரேஜனம் ஏவாரோகஞ்சாஸ்ராவஞ்சாந்தஸ்திஷ்டதோ முஞ்சாஜித் வித்மாஷரஸ்ய பிதரம் பர்ஜன்யம் ஷரதவ்ருஷ்ண்யம் தேனாதேதம்வேஷங்கரம் பிருத்திவ்யாந்தே நிஷேச்சனம் மகிஷ்டே அஸ்துபாலிதி வித்மாஷரஸ்ய பிதரம் மித்ரம் ஷரதவ்ருஷ்ண்யம் தேனாதேதம்வேஷங்கரம் பிருத்திவ்யாந்தே நிஷேச்சனம் மகிஷ்டே அஸ்துபாலிதி வித்மாஷரஸ்ய பிதரம் வருணம் ஷரதவ்ருஷ்ண்யம் தேனாதேதம்வேஷங்கரம் பிருத்திவ்யாந்தே நிஷேச்சனம் மகிஷ்டே அஸ்துபாலிதி வித்மாஷரஸ்ய பிதரம் சந்திரம் ஷரதவ்ருஷ்ண்யம் தேனாதேதம்வேஷங்கரம் பிருத்திவ்யாந்தே நிஷேச்சனம் மகிஷ்டே அஸ்துபாலிதி வித்மாஷரஸ்ய பிதரம் சூரியம் ஷரதவ்ருஷ்ண்யம் தேனாதேதம்வேஷங்கரம் பிருத்திவ்யாந்தே நிஷேச்சனம் மகிஷ்டே அஸ்துபாலிதி யதாந்தேஷோகவீர்ஞோர்யத்வஸ்தாவதீதம் ஸ்ரோதம் ஏவாதேமோத்ரம் உச்சதாம் பகிர்பாலிதி சர்வதம் ப்ரதேஹினத்தீனஹரம் மர்த்ரம் வேஷந்த்யாரீவ ஏவாதேமோத்ரம் உச்சதாம் பகிர்பாலிதி சர்வதம் விஷீதம் தேவஸ்தி விலம்ப முத்ரஸ்யோதேரீவ ஏவாதேமோத்ரம் உச்சதாம் பகிர்பாலிதி சர்வகம் யதேஷுகா பராப ததப ஸ்ருஷ்டாதிசந்தானஹ ஏவாதேமோத்ரம் உச்சதாம் பகிர்பாலிதி சர்வகம் அம்பயோ யந்தத்வபிர்ஜாமயோ அத்வரீயதா ருஞ்சதீர்மதுநாபயாஹ அமூர்யா உபயசூர்யேயாபிர்வாசூர்யஸ்ஸஹ தானோ ஹிம்வந்தத்வரம் அபோ தேவீருபர்வஜேயத்ரகாமப்பிவந்தினஹ
सिन्धुभ्यः कर्त्वम् हविः अप्स्वा आन्तरमृतमप्सुभेषजम् अपामुतः प्रशस्तिभिरश्वाभवथवाजिनो कावो भवथ वाजिनीः आपोहिष्ठामजोभुवस्तान ऊर्जेरधातन महेरणाः यक्षरते यो वः शिवत मोदसस्तस्य भाजयते हनाः उषतीरिव मातराः तस्मारङ्गमामपो यस्य क्षयः यजिन्वथा आपोः जनजथाजनः ईशानावाजयाक्षयन्तेश्चर्षणीनाम् अपोयाः चामिभेषजम् शन्नो देवी अभिष्टयापोः भवन्तु पीतरेः शय्योरभिस्रवन्तु नः अप्सु मे सोमो अब्रवीदन्तर्विश्वाभेषया अग्निम् च विश्वशम्भुवम् आपः प्रणीतभेषजम् वरुहूथन्तम् वे मम ज्योक्षसूर्यम् दृशे शन्नाबोधन्वन्याः शमो सन्तनोऽप्याः शन्नः खनित्रिमापश्रमुजाः कुम्भाभृता शिवानः सन्तु भारषीः स्तुवानमज्ञावहयातु धानम् किमेदिनम् त्वम् हि देव वन्दितो हन्तादस्योर्बभूवीथ आज्यस्य परमे क्षिञ्जातवेदस्तनोमसिन् अग्नेः तौलस्य प्राशाः न जातु धानाम् विलापया विलपन्तु जातु धानाः अर्त्रिणो येकिमेदिनाः अथेदमग्नेनो हविन्दश्च प्रतिहर्यथम् अग्निः पूरारभताम् प्रेन्द्रो रुदतु बाहुवान् ब्रवीतु सर्वो जातु मानजमस्मीत्येत्य पश्याम ते वीर्यम् जातवेदः प्रणो ब्रूहि यातु धानाचक्षः त्वया सर्वे परितप्ताः पुरस्तात्तायन्तु प्रब्रुवाणा उपेदम् आरभस्वजातवेदोऽस्माकार्थाय यज्ञे भूतो नो अग्ने भूत्वा यातु धानान् विलापया त्वमग्ने यातु धानानुपबद्धा इहावः अतैषामिन्द्रो वज्रेणापि शीर्षाणि वृष्टतो इदम् हविर्यातु धानान्नवीषेण विवावहत् य इयम् श्रीमानगरिहतस्तोवताम् जनाः अयम् स्तोवानागमधिमम् स्म प्रतिहर्यत बृहस्पते वशेः लब्ध्वाग्निः सोमाविविध्यतम् यातु धानस्य सोमपदेः प्रजाम् नयस्व च निस्तोवानस्य पातजपरमक्षुतावरम् यत्रैषामग्ने जनीमाधिवेद्धगुहाः सदा मर्त्रिणाहम् जातवेदः ताम् स्तम् ब्रह्मणा वा प्रधानो यज्ञेषाम् शतदर्शमग्ने अस्मिन् वसुपतयबोधायन्दिन्दः पूषावरोणो मित्रो अग्निः इममादित्या उपविश्वे च देवा उत्तरस्मिन् ज्योतिषारयन्तो अस्य देवा प्रदेशि ज्योतिरस्तु सूर्यो अग्निरुतबाहिरण्यम् सपद्माः अस्मदधारे भवन्तोत्तमन्नाकयमधिरोहजेमम् येनेन्द्राय समभरप्पयाम् सुत्तमेन ब्रह्मणा जातवेदः तेन त्वमग्ननिघवर्धजेमम् स जातानाम् श्रेष्ठ्यहारेह्येनम् ऐषाहम् यज्ञमुतवर्चोदेहम् राजस्पोषमुतचित्तान्यग्ने सपत्नाः अस्मदुषारे भवन्तो तमन्नाकयमधिरोहयेमम् अयम् देवानामसो रोविराज दिवसाहि सत्यावरुणस्य राज्ञाः ततस्परि ब्रह्मणा शासदान उग्रस्य मन्योरुधिमन्नयामि नमस्ते राजन्वरुणास्तु मन्यवे विश्वम् शुग्रनिधिकेशि दृग्धम् सहस्रमन्याम् वसोवामि साकम् शतन्दीवादिशरदस्तवायम्
యదో వక్తామేదం నిర్భయా వృజీనం బహు రాజ్ఞస్త్వా సత్యధర్మణో ముంచామి వరుణాదహం ముంచామి త్వా వైశ్వానరాజన్నాహరస్పరి సజాతానుగ్రేహావదబ్రహ్మచాపరిహీనః వషట్టే పూషన్నస్మిన్ సూరావర్యమాహోతాకృణోతు వేధాః శిశ్రతాన్నాకృత ప్రజాతామిపర్వాణి జిహతాం సూతవాహు చతస్రో దివః ప్రతిశశ్చతస్రో భూమ్యా ఉత దేవాగర్భం సమీరయంతాం యోర్నవంతు సూతవే సూషాం యోర్నో దువియోనిం హాపయామసి శ్రయా దూషణే త్వమత్తం నిష్కలే సృజ దేవ మాంసేన పీవసీనేవ మధ్యస్వాహతం అవైదృష్టిశేవలం సునే జరాయివత్తమేవ జరాజోపద్యత వితేభిమేహనం వియోనిం వియనవీనీతే విమాతరం చ పుత్రం చ వికుమారం జరాయుణావ జరాజోపద్యత యథా వాతో యథా మనో యథా పతంతి పక్షిణాః ఏవాత్వం దశమాస్య సాకం జరాయుణా పతావ జరాయోపద్యత జరాయుజ ప్రథమ పుస్తకో వృషా పాత ప్రజాస్తనయన్ నేతి వృష్ట్యా సనోహ మృడాతి తన్వరుజుగో రుజన్యరేకేమోజస్త్రేధాభీతక్రమే అంగే అంగే శోచిషాశిషాన్నమస్కందస్తా హవిషాభిధేమ అంగాన్ సమంగాని హవిషాభిధేమయో అగ్రభేత్ పర్వాః సాగ్రభీత ముంచదీర్షగ్ఞా ఉదయాశయేనం పరుష్పరురా వివేశాజో అస్య యోభ్రజావాతరజాయశ్చ సుష్మో వనస్పతీన్ సజతాం పర్వతాంశ్చ శమ్మే పరస్మై గాత్రాయ శమస్పవరాయ మే శమ్మే చతుర్భ్యో అంగేభ్యశమస్తు తందే నమస్తేస్తు విద్యుతే నమస్తేస్తన యజ్ఞవే నమస్తే అస్పష్మనేజేనా గౌడాశే అస్యసి నమస్తే ప్రవతో నపాద్యతస్తమస్తమోహసి మృడయానస్తనోభ్యోమయస్తోకేభ్యస్కృతి ప్రభవతో నపాన్నమేవాస్తుభ్యం నమస్తే హేతజేతపూషే చ నమః విద్మతే ధామ పరమం గుహాయత్స ముద్రే అనందర్నిహీరాధిరాభీ దేవాసృజంత విశ్వయిషుం కృణ్వాణాసనాయృష్ణం సామో మృడ విదతే కృణానాస్తే నమోస్తు దేవి భగవస్యావర్జ ఆదిష్టది వృక్షాది వస్త్రజం మహాబుద్ధలివ పర్వతోద్యోగ్విదృష్టాస్తేషా తే రాజన్ కన్యా మధూర్నిధూర్యతాయ్యమ సా మాతుర్బధ్యతాం గృహేతో భ్రాతురో పితుః ఏషా తే కులపారాజంతామూతే పరిదధ్మసి జోగ్విదృష్టా సా తా ఆజేష్ణః సమోప్యాత్ అసీతస్య తే బ్రహ్మణా కశ్యపస్య జయస్య చ అంతఃకోశమేవ జామయోపి నహ్యామి తే భగం సం సంవంతోంధవస్తం వాతాస్తంపదత్రిణాః ఇమం యజ్ఞం ప్రతిభో మేజుషంతాం సం స్వామ్యేణ హవిషాజుభోమి ఇహైవ హవమాయాతమైహలం శ్రావణాహుతేమం వర్ధయత గిరః ఇహై సర్వోజః పశురస్మిన్ తిష్ఠతు జారయిః యే నదీనాం సంస్రవం జుంధాదస్సవక్షీనాః తేభ్యం మే సర్వైః సంస్రావైర్ధనం సంస్రావయామసి యే సద్విషః సంస్రవంతి క్షీరస్య చోదయకస్య చ తేభిర్మే సర్వైః సంస్రావైర్ధనం సంస్రావయామసి రాత్రి ముదస్తురు రాజభత్రిణాః
अग्निस्तुलीयो यातुहासो अस्मभ्यमधिप्रवत् श्रीसायाध्याग्निरुपावति श्रीशम् महेन्द्रप्रायच्छत्तसङ्गया दुशातनम् इदम् निष्कन्धम् सहत इदम् बाधते अत्रिणाः अनेन विश्वाससहेजा जातानि विशाच्याः यदि नोगाम्हम् निरद्यश्वम् यदि पूरुषम् तन्त्वासीलेन विद्यामोजथानोऽसो अवीरः अमूर्यायन्ति योषितो हिरालोहितवाससः अभ्रातरैव रामयस्तिष्ठन्तु हतवर्जसः तिष्ठावरे तिष्ठपर उतत्तम् तिष्ठमध्यमे कनिष्ठिका च तिष्ठादिद्धमनिर्म् महि शतस्य धमनीनाम् सहस्रस्य हिराणाम् अस्थुरिन्मध्यमा इमा स्वाकमन्दाः अरंसत परेवस्विक तावती हनोर्बृहत्यक्रमेत् तिष्ठते रयतासुकम् निर्लक्ष्यम् लाम्यान्निरलातिम् सुवामसि अथया भद्रातानीर प्रजयारातिम् नयामसि निरलाणिम् सवितासा विषक्पदोर्निरहस्तयोर्वरुणो मित्रो निरस्मभ्यमनोमतीरराणा प्रेमाम् देवासा विषस्तौभगाय यत्र आत्मनि तन्वाम् घोरमस्ति यद्भागेशेषु प्रतीतक्षणेव सर्वम् तद्वाचापहन्मो वयम् देवस्त्वा सवितासूदयतु ऋष्यपतीम् वृषदतीम् घोषेधाम् विधमापुरा विलीढ्यम् लाम्या आन्तास्मन्नाशयामसि मानो विदन्विम् व्याधिनो माभिव्याधिनो विदन् आराच्छरम् व्या अस्मद्विषोदीरिन्द्रपातय विश्वम् च अस्मच्छरः परन्तु जे हस्ताये चास्याः दैवीर्मनुष्येष भो ममामित्रान् विविध्यत यो नस्को यो अरणस्त जात उतनिष्ठो यो अस्माभिदासति रुद्रश्च रम्यरीतान् ममामित्रान् निविध्यतो यः सपत्नो यो सपत्नो यश्च द्विषन्नपादिनः देवास्तम् सर्वे धूर्वन्त ब्रह्मवर्म ममान्तरम् अदाहर्भवतु देवतो मास्मिन् यज्ञे मारुतो मृणतानः मानो विदभिभामो अशस्त्यर्मानो विदद्रिजिना द्वेष्याय यो अद्यतेऽन्यो वधो हरूणा मुदीरते युवन्तम् मित्रावरुणामस्मद्याः वयतम् परि इतश्च यमयुतश्च यद्वधम् वरुणयावय यावयावधम् शापयुक्ता महाम् अस्य मित्रसाहोऽस्त्रितः न यस्य हन्यते सखा न जीयते कदाचन स्वस्तिना विशाम् पतिर्वृत्रहाविरुधो वशी वृषेन्द्रः पुररेतु नः सोमपाभयङ्करः विनरिन्द्रमधो जहिनीचारच्छ पृतन्यतः अभमङ्गमजातमो यो अस्माभिदासति विरक्षो विमृधो जहि वृत्रस्य हनोरुज विमन्युमिन्द्रवृत्रहन्नमित्रस्याभिदासतः अपेन्द्रद्विषतो मनो प्रजिज्ञासतो अयम् विमच्छवरी यो यावयावधम् अनुसोर्जयताम् हृद्योतो हरिवाचते गोरोहीतस्य वर्णेन तेन त्वा परितध्वसि परित्वारोहीतैर्वर्णैर्दीर्घायुत्वायध्वसि यथायमरमाशयतो अहरितो भुवत् यारोहिणीर्देवत्याभो या उतरोहिणीः रूपम् रूपम् वयो वयस्ताभिष्ट्वा परितध्वसि सुकेषु ते हरिमाणम् रोपणाकासु दध्वति अथो हारिद्रवेषु ते हरिमाणम् निदध्वति
नक्तम् जातास्योषधे रामे कृष्णे असिग्नि च इदम् राजयजयघासम् फलितम् च यत् किलासम् च फलितम् च निरितो नाशरापृषत् आ त्वा स्वविशताम् वर्णपराः शुभ्रानि पादय असीतन्ते प्रलयनमास्थानमसीतम् तव असिग्निजस्योषधे निरितो नाशरापृषत् अस्थिजस्य किलासस्य तनूजस्य जयत्वमि दूष्यागतस्य ब्रह्मणा लक्ष्मश्वेतमानीनसम् सुपर्णो जातः प्रथमस्तस्य त्वम् वित्तमासिथ तदासुरीयुधाजिता रूपम् चक्रे वनस्पतीन् आसुरीचक्रे प्रथमेदम् किलासेषदमिदम् कीलासनाशनम् अनेन किलासम् सरोपाकरत्वजम् सरोपा नाम ते माता सरोपो नाम ते पिता सरूपकृत्तमोषधे सा सरूपमिदम् क्रेधि श्यामासरूपम् करणे पृथिव्याध्युद्भृता इदमोषप्रसाधयमुनाः रूपाणि कल्पय यदग्निरापो अदहद्रविश्चयत्राकण्वम् धर्म कृतो नमांसि तत्र ताहुः परमम् चरित्रम् सनसम् विद्वान्तरिरङ्घिरक्मन् यद्यर्चर्यदिवाशिष्टकल्येषीवाते जनित्रम् नामाहादिहरितस्य देवसरस्तम् विद्वान् परिवृङ्घिरक्मन् यदि शोको यदि वाभिशोको यदि वाराज्ञो वरुणस्यासि पुत्रः रोणुर्नामाहादिहरितस्य देवसरस्तम् विद्वान् परिवृङ्घिरक्मन् नमः सीताय तग्मने नमो रूराय शोचिषे कृणोमि योऽन्येद्युरोभयद्युरभ्ये चितृतीयकाय नमो अस्तु तग्मने आरे एषा वसपदस्तु हेतिर्देवासो असत् आरे अस्मायमस्त्यथा सकासामस्मभ्यमस्तु राजस्तखेन्द्रो भगस्तविता चित्रराधाः यूयम् नः प्रवतो न पान्मरोतः सौर्यप्रजसः शर्म यच्छात सप्रथाः सुषोदत मृडत मृडयास्तनोभ्योमयस्तोकेभ्यस्कृति अमोः पारे पृथाक्मस्त्रिशप्तारिद्रराजवः तासाञ्जराजो गर्भजमक्ष्यामस्य धारः परिपन्थिनाः ेतुदन्तदीविनागमिभ्रति विश्वक्पुनर्भुवा मनोसा वृद्धाघायवाः नवः समाशकन्नार्भकाभिधाः दृढो वेणोरद्गायमाभिदोसा वृद्धाघायवाः प्रेतम् पादौ प्रस्फोरतम् वहतम् प्रणतो गृहान् इन्द्राण्ये तु प्रथमाजिता मोषिता पुरः उपप्रागाद्देवो अग्नेरक्षोहामी हजातनः दहन्नपद्वया विना जातुधानाम् किमेदिनाः प्रतीदह जातुधानाम् प्रतीदेव किमेदिनाः प्रतीते कृष्णवर्तने सन्दह जातुधान्याः या शशापशमानेन जाधम् मूरमादधे जानदस्य हरणाय जातमाहारेभे लोकमत्तु सा पुत्रमत्तु जातुधाने स्वसाहारमुतनत्यम् अधामितो विकेश्यो विघ्नताम् यातुधान्यो विदृतम् यन्तापराय्याः अभीवर्तेन मणिनाजेनेन्द्रो अभिवावृधे तेनास्मान् ब्रह्मणस्पतेभिराष्ट्राय वर्धय अभिवृत्य सपत्नाः नभिजानो अराहादयः अभिप्रेतन्यन्तम् दृष्टाभिजानो दुरस्यति अभित्वा देवस्तविताभिसोमो अभिवृधत् अभित्वा विश्वाः भूतान्यभिवर्तो यथा सति अभिमर्तोऽभिमवस्तपत्नक्षयणो मणिः राष्ट्राय मह्यम् बध्यताम् सपत्नेभ्यः पराभुवे उदयसौ सौर्योऽगादिरम् महामकम् वचाः
यदाहम् शत्रोदाहन्यपत्नस्तपत्नः स्वपत्नक्षयनो मृषाभिराष्टो मृषा स हि यथाहमेषाम् विदस्य च विश्वे देवावसवो रक्षदेममुतादित्याजाकृतयोजमस्मिन् मेमम् सनाभिहृतवान्यनाभिर्मेमम् प्रापक्पौरुषेजो वधोरः एवो देवा पितरो ये च पुत्रास्तदेदसो मे शृणुतेत मुक्तम् सर्वेभ्यो भक्परिदाम् एतम् स्वदेनम् जगदेवहथ एतेवादिविष्ठये पृथिव्याम् ये अन्तरिक्षपोषधीषु पशुष्वप्स्वान्तः ते कृणुत जलसमायोरस्मै शतमन्यान् परिवृणक्तु मृत्यो येषाम् प्रयाजा हुतवानुयाजा हुतभागाहुतादश्च देवाः येषाम् भक्पञ्च प्रतिशो भक्तास्तान्वो अस्मै सत्र शतः कृणोमि आशानामाशापालेभ्यश्चतुर्भ्यो अमृतेभ्यः इदम् भूतस्याध्यक्षेभ्यो विधेमः वयम् यादानामाशापालाश्चत्वारस्तनदेवाः तेनो निर्णत्याः पाशेभ्यो मुञ्चलाम् हरतो अम्भतः अश्रामस्ता हविषाय जाम्यश्लोणस्ताधृतेन जुहोमि यादानामाशापालस्तुरीयो देवस्तनस्वभूतमेहभक्षत् स्वस्ति मात्रभुत मित्रेणोऽस्तु स्वस्तिभ्यो जगते पुरुषेभ्यः विश्वम् सुभूतम् सुविदत्रन्नोऽस्तुर्जोगेवदेशे वसूयम् इदम् जनासो विदध महद्ब्रह्म वदिष्यति कदत्पृथिव्याम् नो दिविजेन प्राणन्ति वीरुधाः अन्तरिक्षासाम् स्थामश्राम् दसदामिव आस्थानमस्य भूतस्य विदुष्टद्वेधसो न वा यद्रोदशीरजमाने भूमिश्च निरतक्षरम् आर्द्रम् ददद्य सर्वभुत्रस्येव श्रोत्याः विश्वमन्यामभिमारतन्यस्यामधिश्रितम् दिवे च विश्ववेदसे पृथिव्यै चाकरन्नमाः हिरण्यवर्णाश्रुतयः पापकायासु जातस्य पितायाः या अग्निम् गर्भम् नधिरे सुवर्णास्तानापश्यंस्यो न भवन्तो यासाम् राजा वरुणो यातिमध्ये सत्यादृते अवपश्यञ्जनानाम् या अग्निम् गर्भम् नधिरे सुवर्णास्तानापश्यंस्यो न भवन्तो यासाम् देवादिकृण्वन्ति भक्षय्या अन्तरिक्षे बहुधा भवन्ति या अग्निम् गर्भम् दधिरे सुवर्णास्तानापश्यम् सो न भवन्तु शिवेन मा चक्षुषापश्यतापशिवया तन्वोपस्पृशतत्वचम् मे घृतश्रुतश्रुतयोगास्तानापश्यम् सो न भवन्तु इयम् मेरुन्मधो जाता मधूना त्वाखनामसि मधोरधि प्रजादासिधानो मधुमतस्कृति जिह्वायाग्रे मधूमे जिह्वा मूले मधूलकम् ममेतः क्रतावसो मम चित्तमुपायाति मधूमन्मे निक्रमणम् मधूमन्मे पराय